हरिः ॐ एकादश प्रातः प्रातर्गव्याः गव्याः पशवः पशव आलभ्यन्ते लभ्यन्ते छगलः छगलः कल्माषः कल्माषः किकिदीभिः किकिदीभिर्विदीगयः विदीगयस्ते ते त्वाष्ट्राः त्वाष्ट्राः सौरीः सौरेर्नवश्वेताः श्वेता वशाः वशा अनुबन्ध्याः अनुबन्ध्या भवन्ति अनुबन्ध्या इत्यनुबन्ध्याः भवन्त्याग्नेयः आग्नेय ऐन्द्राग्नः ऐन्द्राग्न आश्विनः ऐन्द्राग्न इत्यैन्द्रा अग्नः आश्विनस्ते ते विशालयूपे विशालयूप विशालयूप इति विशालयूपे आलभ्यन्ते लभ्यन्त इति लभ्यन्ते विषङ्गास्त्रयः त्रयो वासन्ताः वासन्ताः सारङ्गाः सारङ्गास्त्रयः त्रयो ग्रैष्माः ग्रैष्माः पृषन्तः पृषन्तस्त्रयः त्रयो वार्षिकाः वार्षिकाः पृष्णयः पृष्णयस्त्रयः त्रयः शारदाः शारदाः पृष्णिसख्ताः पृष्णिसख्तास्त्रयः पृष्णिसख्ता इति पृष्णिसख्ताः त्रयो हैमन्तिकाः हैमन्तिका अवलिप्ताः अवलिप्तास्त्रयः अवलिप्ता इत्यवलिप्ताः त्रयः शैशिराः शैशिराः संवत्सराय संवत्सराय निवक्षसः संवत्सरायेति संवत्सराय निरक्षस इति निवक्षसः यो वै मा अयथा देवतम् अयथा देवतमग्निम् अयथा देवतमित्ययथा देवतम् अग्निम् चिनुते चिनुत आदेवताभ्यः देवताभ्यो वृष्यते वृष्यते पापीयान् पापीयान् भवति भवति यः यो यथा देवतम् यथा देवतन्न यथा देवतमिति यथा देवतम् न देवताभ्यः देवताभ्य आवृष्यते वृष्यते वसीयान् वसीयान् भवति भवत्याग्नेया आग्नेया गायत्र्या गायत्र्या प्रथमां चितिमभिमृशे मृशे तृष्टुभा द्वितीया जगत्या तृतीयामनुष्टुभा अनुष्टुभा चतुर्थी अनुष्टुभेत्यनुष्टुभा चतुर्थीं पञ्च्या पञ्चमीं
पञ्चमीं यथा देवतमेव यथा देवतमिति यथा देवतम् एवाग्निम् चिनुतेन न देवताभ्यः वृष्यते वसीयान् भवति इडायै वै वा एषा विभक्तिः पशवः विभक्तिरिति विभक्तिः पशव इडा पशुभिरेनम् पशुभिरिति पशुभिः एनम् चिनुते यः यो वै प्रजापतये प्रतिप्रोच्य प्रजापतये प्रतिप्रोच्याग्निम् प्रतिप्रोच्येति प्रतिप्रोच्य अग्निम् चिनोति नार्तिम् आर्तिमा आर्च्छति अश्वावभितः तिष्ठेताम् कृष्णः कृष्ण उत्तरतः श्वेतः उत्तरत इत्युत्तरतः श्वेतो दक्षिणः दक्षिणस्थौ आलभ्येष्टकाः आलभ्येत्यालभ्य इष्टका उपदध्यादेतद्वै प्रजापते रूपम् प्रजापतेरिति प्रजापतेः रूपम् प्राजापत्योऽश्वः प्राजापत्य इति प्राजापत्यः अश्वः साक्षादेव साक्षादिति साक्षात् एव प्रजापतये प्रतिप्रोच्य प्रजापतय इति प्रजापतये प्रतिप्रोच्याग्निम् प्रतिप्रोच्येति प्रतिप्रोच्य अग्निम् चिनोति नार्तिम् आर्तिमा आर्च्छति एतद्वै वा अह्नो रूपम् यच्छ्वेतः श्वेतोऽश्वः अश्वो रात्रियै कृष्णः कृष्ण एतदह्नः अह्नो रूपम् यदिष्टकाः इष्टका रात्रियै पुरीशमिष्टकाः इष्टका उपधास्यन् श्वेतम् उपधास्यन्नित्युपधास्यन् श्वेतमश्वम् अभिवृषेत् पुरीशमुपधास्यन् कृष्णम् उपधास्यन्नित्युपधास्यन् कृष्णमहोरात्राभ्यामेव अहोरात्राभ्यामित्यः रात्राभ्याम् एवैनम् चिनुते हिरण्यपात्रम् मधोः हिरण्यपात्रमिति हिरण्यपात्रम् मधोः पूर्णम् ददाति मधव्योऽसानि
असानीति इति सौर्या सौर्या चित्रवत्या चित्रवत्या वा चित्रवत्येति चित्रवत्या अवेक्षते ईक्षते चित्रम् चित्रमेव एव भवति भवति मध्यन्दिने मध्यन्दिनेष्वम् अश्वमव अवघ्रापयति घ्रापयत्यसौ असौ वै वा आदित्यः आदित्य इन्द्रः इन्द्र एषः एष प्रजापतिः प्रजापतिः प्राजापत्यः प्रजापतिरिति प्रजापतिः प्राजापत्योऽश्वः प्राजापत्य इति प्राजापत्यः अश्वस्तम् तमेव एव साक्षात् साक्षादर्थोति साक्षादिति साक्षात् अर्थोतीत्यर्थोति त्वामग्ने अग्ने वृषभम् वृषभम् चेकिदानम् चेकिदानम् पुनः पुनर्युवानम् युवानम् जनयन् जनयन्नुपागाम् उपागामित्युपा आगाम् अस्थूरिणः नो गार्हपत्यानि गार्हपत्यानि सन्तु गार्हपत्यानि गार्हपत्यानि सन्तु धिक्मेन धिक्मेन नः नो ब्रह्मणा ब्रह्मणा सन् सगोशिषाधि शिषाधीति शिषाधि पशवो वै वा एते एते यत् यदिष्टकाः इष्टकाश्चित्याम् चित्याम् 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 वृषभम् चित्याम् चित्यामिति चित्याम् चित्याम् वृषभमुपा उपदधाति दधाति मिथुनम् मिथुनमेव एवास्य अस्य तत् तद्यज्ञे यज्ञे करोति करोति प्रजननाय प्रजननाय तस्मात् प्रजननायेति प्रजननाय तस्मात् यूथे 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 यूथार्षभः यूथे यूथ इति यूथे यूथे अर्षभ इत्युषभः संवत्सरस्य प्रतिमाम् संवत्सरस्येति संवत्सरस्य प्रतिमायाम् प्रतिमामिति प्रतिमाम् यान्वा रात्रि रात्र्युपासते उपासत इत्युपासते प्रजाको सुवीराम् प्रजामिति प्राजा सुवीराम् कृत्वा सुवीरामिति सुवीराम् कृत्वा विश्वम् विश्वमायुः आयुर्वी यष्णवत् अष्णवदित्यष्णवत् प्राजापत्यामेताम् प्राजापत्यामिति प्राजापत्याम् एतामुपा उपदधाति दधातीयम् इयम् वावैषा एषैकाष्टका एकाष्टका यत् एकाष्टकेत्येका अष्टका यदेव एवैकाष्टकायाम् एकाष्टकायामन्नम् एकाष्टकायामित्येका अष्टकायाम् अन्नम् क्रियते क्रियते तत् तदेव एवैतया एतया वा अवरुन्धे रुन्ध एषा एषा वै प्रजापतेः प्रजापतेः कामदुघा प्रजापतेरिति प्रजापतेः
पदेः कामदुघातया कामदुघेति कामदुघा तयैव एव यजमानः यजमानो मुष्मिन् अमुष्मिल्लोके अग्निम् दुहे दुहे येन देवा ज्योतिषा ज्योतिषोर्ध्वाः ऊर्ध्वा उदायनु येन उदायन्नित्युत आयन् येनादित्याः आदित्या वसवः वसवो येन रुद्रा इति रुद्राः येनाङ्गिरसः अङ्गिरसो महिमानमानशुः आनशुस्तेन तेनैतु यजमानः यजमानस्वस्ति स्वस्तीति स्वस्ति सुवर्गाय वै सुवर्गायेति सुवहागाय वा एषः एष लोकाय चीयते यद् यदग्निः अग्निर्येन देवाज्योतिषा ज्योतिषोर्ध्वाः ऊर्ध्वा उदायन्निति उदायन्नित्युत आयन् इत्युक्षम् समिन्धे इन्ध इष्टका एवैताः एता उपधत्ते धत्ते वानस्पत्याः सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्यै शतायुधाय समष्ट्या इति समष्ट्यै शतायुधाय शतवीर्याय शतायुधायेति शतायुधाय शतवीर्याय शतोदये शतवीर्यायेति शतावीर्याय शतोदयेऽभिमादिशाहे शतोदय इति शताउदये अभिमादिशाह इत्यभिमादिशाहे शतयः योनः नः शरदः शरदो अदीतानिन्द्रः इन्द्रो नेषदति दुरितानि विश्वा दुरितानीति दुरितानि विश्वेति विश्वा ये चत्वारः पथयः पथयो देवयाना अन्धरा देवयाना इति देवयानाः अन्तरा द्यावा पृथिवी वियन्ति द्यावा पृथिवी इति द्यावा पृथिवी वियन्तीति वियन्ति तेषायः यो अजीतिमावहात् तस्मै आवहादित्यावहात् तस्मै नः नो देवाः परिदत्ता दत्तेह इह सर्वे सर्व इति सर्वे ग्रीष्मो हेमन्त उदनः नो वसन्तः वसन्तः वरुषाः सुवितन्नः नो अस्त्वित्यस्तु तेषाम् ऋतूनागो शतशारदानाम् निवाते शतशारदानामिति शताशारदानाम् निवात एषाम् निवात इति निवाते
तेषामभये अभये स्याम श्यामेति श्याम इदुवत्सराय परिवत्सराय इदुवत्सरायेति वत्सराय परिवत्सराय संवत्सराय परिवत्सरायेति परिवत्सराय संवत्सराय कृणुता संवत्सरायेति संवत्सराय कृणुता बृहन्नमः नम इति नमः तेषाम् भयम् भयगो सुमतौ यज्ञियानाम् सुमदाविति सुमतौ यज्ञियानाम् ज्योगजीताः अजीताः अहताः स्याम श्यामेति श्याम भद्रान्नः न श्रेयः श्रेयस्सम् समनैष्टा अनैष्टदेवाः देवास्त्वया त्वया वसेन अवसेन समशीमहि अशीमहि त्वेति त्वा सनः नो मयो भूः पितो मयो भूरिति मयः पितो पितो आविशस्व विशस्वशम् शन्तोकाय तोकाय तनुवे स्योनः स्योन इति स्योनः अस्यानीरेताः एता उपदधाति दधात्येताः एता वै देवताः देवता अपराजितास्ताः अपराजिता इत्यपराजिताः ता एव प्रविशति विशति नैव एव जीयते ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् यदर्थमासाः मासाः अर्धमासा इत्यर्था मासाः मासा अतवः संवत्सरः संवत्सर ओषधीः संवत्सर इति संवत्सरः ओषधीः पचन्त्यथा अथ कस्मादन्याभ्यः अन्याभ्यो देवताभ्यः आक्रयणम् निरुप्यते उप्यतमिति इत्येताः एता हि तद्देवताः देवता उदजयन्नित्युत अजयन् यदुभ्यः अदुभ्यो निर्वपेत् अदुभ्य इत्युतोभ्यः निर्वपेत् देवताभ्यः निर्वपेदिति निर्वपेत् देवताभ्यः समदम् दध्यात् समदमिति सापदम् दध्यादाग्रयणम् आग्रयणम् निरुप्यैताः निरुप्येति निरुप्य एता आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोत्यर्धमासान् अर्धमासानेव अर्धमासानित्यर्धमासान् एव मासान् संवत्सरम् प्रीणाति संवत्सरमिति संवत्सरम् प्रीणाति न देवताभ्यः समदम् दधाति समदमिति सामदम्
भद्राद् भद्रान्वः न श्रेयः श्रेयस्सम् समनैष्ट अनैष्टदेवाः देवाग्नि इत्याह आह हुताद्याय हुताद्याय यजमानस्य हुताद्यायेति हुता अद्याय यजमानस्यापराभावाय अपराभावायेत्यपराभावाय इन्द्रस्य वज्रः वज्रोऽसि असि वार्त्रघ्नः वार्त्रघ्नस्तनूपाः वार्त्रघ्न इति वार्त्रघ्नः तनूपानः तनूपा इति तनूपाः न प्रतिस्पशः प्रतिस्पश इति प्रतिस्पशः यो नः पुरस्ताद् पुरस्ताद् दक्षिणतः दक्षिणतः पश्चात् पश्चादुत्तरतः उत्तरतो घायुः उत्तरत इत्युत्तरतः अघायुरभिलासति अघायुरित्यघायुः अभिलासत्येदम् अभिलासतीत्यभिलासति एतकोशः सोऽश्मानम् अश्मानमृच्छतु अच्छद्वित्युच्छतु देवासुराः संयत्ताः देवासुरा इति देवा असुराः संयत्ता आसन् संयत्ता इति संयत्ताः आसन्ते ते सुराः असुरा दिग्भ्यः दिग्भ्यः दिग्ध इति दिग्भ्यः आबाधन्त अबाधन्ततान् तान् देवाः देवाश्वा विश्वा च वज्रेण वज्रेण च वा अपानुदन्त अनुदन्तयत् यद्वज्रणीः वज्रणीरुपदधाति उपदधातीश्वा उपदधातीत्युपदधाति विश्वा चैव एव तत् तद्वज्रेण वज्रेण च यजमानः यजमानो भ्रातुर्यानप अपनुदते नुदते दिक्षु दिक्षुपा उपदधाति दधाति देवपुराः देवपुरा एव देवपुरा इति देवपुराः एवैताः एतास्तनूपानीः तनूपानीः परि तनूपानीरिति तनूपानीः पर्यूहते ऊहते अग्नाविष्णु अग्नाविष्णु सजोषसा अग्नाविष्णु इत्यग्नाविष्णु सजोषसेमाः सजोषसेति सा जोषसा इमा वर्धन्तु वर्धन्तु वाङ्गिरः गिर इति गिरः जुम्नैर्वाजेभिः वाजेभिरा आगतम् गतमिति गतम् ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् यन्न देवतायै देवतायै जुह्वति जुह्वत्यथा अथ किन्देवत्या किन्देवत्यावसो किन्देवत्येति किम् देवत्या वसोर्धारा धारेति इत्यग्निः अग्निर्वसुः वसुस्तस्य तस्यैषा एषा धारा धारा विष्णुः विष्णुर्वसुः वसुस्तस्य तस्यैषा एषा धारा धारा आज्ञावैष्णव्या आज्ञावैष्णव्यच्च आज्ञावैष्णव्येत्या
अजावसाः वसोर्धाराम् धारान् जुहोति भागधेयेन भागधेयेनैव भागधेयेनेति भागधेयेन एनौ समर्थयति अर्थयत्यथो अथो एताम् अथो इत्यथो एतामेव एवाहुतिम् आहुतिमायतनवतीम् आहुतिमित्याहुतिम् आयतनवतीम् करोति आयतनवतीमित्यायतनवतीम् करोति यत्कामः यत्काम एनाम् यत्काम इति यत् कामः एनाम् जुहोति जुहोति तदेव एवावा अवरुन्धे रुन्धे रुद्रः रुद्रो वै वा एषः एष यदग्निः अग्निस्तस्य तस्यैते एते तनुवो एते तनुवो घोरा घोरान्या अन्या शिवा शिवान्या अन्या यच्छतरुद्रेयम् शतरुद्रेयम् जुहोति शतरुद्रेयमिति शतरुद्रेयम् जुहोति यैव एवास्य अस्य घोरा घोरा तनोस्ताम् तान् तेन शमयति शमयति यद्वसाः वसोर्धाराम् धारान् जुहोति जुहोति यैव एवास्य अस्य शिवा शिवा तनोस्ताम् तान् तेन प्रीणाति यः यो वै वसोः वसोर्धारायै प्रतिष्ठाम् वेद प्रतिष्ठामिति प्रतिष्ठाम् वेद प्रत्येव एव तिष्ठति यद् यदाज्यम् आज्यमुच्छिष्येत उच्छिष्येत तस्मिन् उच्छिष्येतेत्युच्छिष्येत तस्मिन् ब्रह्मोदनम् वजे ब्रह्मोदनमिति ब्रह्मोदनम् पचेत्तम् ब्राह्मणाः ब्राह्मणाश्चत्वारः चत्वारः प्राश्नीयुः अश्नीयुरेषः एष वै वा अग्निः अग्निर्वैश्वानरः वैश्वानरो यद्ब्राह्मणः ब्राह्मण एषा खलु वै वा अग्नेः प्रिया यद्वैश्वानरः प्रियायामेव एनाम् तनुवाम् प्रति प्रतिष्ठापयति स्थापयति चतस्रो धेनोर्दद्यात्ताभिरेव एव यजमानः अमुष्मिन्लोके अग्निम् दुहे इति दुहे चित्तिम् जहामि मनसा घृतेनेति इत्याह अनाभ्या वै नामैषा एषाहुतिः आहुतिर्वैश्वकर्मणि आहुतिरित्याहुतिः
वैश्वकर्मणि न वैश्वकर्मणीति वैश्वकर्मणि नैनम् एनम् चित्यानम् भ्रातृव्यः भ्रातृव्या लभ्नोति लभ्नोत्यथो अथो देवताः अथो इत्यथो देवता एवाव अवरुन्धे रुन्धेऽग्ने अग्नेतम् तमद्य इति पञ्चाजुहोति जुहोति पञ्चाहुत्या आहुत्या यज्ञमुखम् आहुत्येत्याहुत्या यज्ञमुखमिति यज्ञमुखम् आरभते रभते सप्तते ते अग्ने समिधः सप्त समिध इति समिधः सप्त जिह्वा इति इत्याह होत्राः होत्रा एवाव अवरुन्धे रुन्धेऽग्निः अग्निर्देवेभ्यः अक्रामद्भागधेयम् भागधेयमिच्छमानः भागधेयमिति भागधेयम् इच्छमानस्तस्मै तस्मा एतद्भागधेयम् भागधेयम् न भागधेयमिति भागधेयम् प्रायच्छन् अयच्छन्नेतत् एतद्वै वा अग्नेरग्निहोत्रम् अग्निहोत्रमेतर्हि अग्निहोत्रमित्यग्निहोत्रम् एतर्हि खलु वै वा एषः एष जातः जातो यर्हि सर्वश्चितः चितो जातायैव एवास्मै अस्मा अन्नमपि दधाति सः स एनम् प्रीतः प्रीणाति वसीयान् भवति ब्रह्मवादिनो वदन्ति ब्रह्मवादिनः इति ब्रह्मवादिनः वदन्ति यदेषः एष गार्हपत्यश्चीयते गार्हपत्य इति गार्हपत्यः चीयतेऽथ अस्याहवनीयः आहवनीय इति आहवनीय इत्याहवनीयः इत्यसौ असावादित्यः आदित्य इति ब्रूयादेतस्मिन् हि सर्वाभ्यो देवताभ्यो जुह्पतिः एवं विद्वानग्निम् चिनुते साक्षादेव साक्षादिति साक्षात् एव देवतार्थाति अर्थात्यग्ने अग्ने यशस्विनो यशसेवम् इममर्पय इन्द्रावतीमपचितीम् इन्द्रावतीमितीन्द्रावतीम् अपचितीमिह अपचितीमित्यपचितीम् इहा आवह वहेदिवः अयम् मूर्धा परमेष्ठे सुवर्चाः समानाः सुवर्चा इति सुवर्चाः
श्लोकः उत्तमश्लोकोऽस्तु उत्तमश्लोक इत्युत्तमः श्लोकः अस्त्वित्यस्तु भद्रम् पश्यन्तः पश्यन्त उपसेदुः सेतुरग्रे अग्रे तपः तपो दीक्षाम् ऋषयः अदयः सुवर्विदः सुवर्विद इति सुमः विदः ततः क्षत्रम् बलमोदः ओदश्च जातम् तदस्मै देवा सन्नवन्तु नमन्विधिनवन्तु धाता विधाता परमा विधाते धाता परमो हरिः ॐ श्रीकान्ताय कल्याणविधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। Oh